चतुर्थस्कन्धः अथ सप्तदशोऽध्यायः। मैत्रेय उवाच एवं स भगवान् वैन्यः व्यापितो गुणकर्मभिः छन्दयामास तान् कामैः प्रतिपूज्याभिनन्द्य च ब्राह्मणं प्रमुखान् वर्णान् विद्यामात्य पुरोधसः पौरान् जानपदान् श्रेणीः प्रकृति समपूजयत् ब्राह्मण प्रमुखान् वर्णान् विद्यामान्य पुरोधसः पौरान् जानपदान् श्रेणीः प्रकृति समपूजयत्। विदुर उवाच कस्मादधार गोरूपम् धरित्री बहुरूपिणी यां दुदोह पृथुस्तत्र को वत्सो दोहनं च किम् प्रकृत्या विषमा देवी कृता तेन समा कथम् तस्य मेध्यं हयं देवः तस्य हेतोरपाप अपाहरत् सनत्कुमारात् भगवतः ब्रह्मन् ब्रह्मविदुत्तमात् लब्ध्वा ज्ञानं सविज्ञानम् प्रादर्शिकां गतिं गतः ब्रह्मन् ब्रह्मविदुत्तमात् लब्ध्वा ज्ञानं सविज्ञानं प्रादर्शिकां गतिं गतः यच्छान्यदपि कृष्णस्य
यज्ञान्यदपि कृष्णस्य भवान् भगवतः प्रभोः भगवन् भगवतः प्रभाः श्रवस्तु श्रवतः पुण्यम् श्रवतः पुण्यम् पूर्वदेह कथाश्रयम् यज्ञान्यदपि कृष्णस्य भगवान् भगवतः प्रभाः श्रवस्तु श्रवतः पुण्यम् पूर्वदेहकथाश्रयम् रक्ताय मेनुरक्ताय भक्ताय मेनुरक्ताय कवचाधोक्षजस्य च वक्तुमर्हसि यो दृह्यते वैन्यरूपेण गामिमान् सूत उवाच चोदितो विदुरेणैवम् वासुदेव कथां प्रति प्रशस्यतं प्रीतमनाम् मैत्रेयः प्रत्यभाषत मैत्रेय उवाच यदाभिषिक्तः पृथुरङ्गविप्रैः आमन्त्रितो जनतायाश्च पालः प्रजानिरन्वेषिति पृष्टयेत्य शिक्षामदेहापतिमभ्यवोचन् वयं राजञ्जाटरेणाभितप्ता यथाग्निना कोटरतस्थेन वृक्षाः स्वामद्ययाता शरणं शरण्यम् यस्वादितो वृत्तिकरः पतुर्णः तन्नो भवानी हतुरातवीर्णम् क्षुधार्तितानां नरदेव देव
यावन्ननं श्यामः उज्जितोर्जा वार्तापतिस्त्वं किल लोकपालः मैत्रेय उवाच क्रतुः प्रजानां करुणम् निशम्य परिदेवितम् दीर्घं दध्यौ कुरु श्रेष्ठ निमित्तं सोऽन्वबध्यत व्यवसितो बुद्ध्या प्रगृहीत शरासनः स्कन्ददेवि शिखं भूमेः क्रुद्धः त्रिपुरः यथा प्रवेपमाना धरणी ईशान्योदायुधं शतम् गौ सत्यभाद्रवद्भीता मृगीव मृगयुद्धृता तामन्वधावत्तद्वैन्यः इतितोऽत्यरुणे क्षणः करं धनुषि सन्धाय यत्र यत्र पलायते सादिशो विदिशो देवी रोदसी चान्तरं तयोः धावन्ति तत्र तत्रैनं ददर्शानुद्यतायुधम् सादिशा विदिशा देवी राजसी शान्तरं दयाः धावन्ति तत्र तत्रेण जयाशानुद्यतायुधम् लोकेनाविन्ददत्राणम् लोकेनाविन्ददत्राणम्
मेनामित्योरिव प्रजाः त्रस्ता तदानिव वृते हृदयेन विधूयता हृदयेन विजूयता उवाच च महाभागम् धर्मज्ञापन्नवत्सल त्राहि मामपि भूतानाम् पालनेव स्थितो भवान् तत्त्वं जिघांससे कस्मात् दीनामकृतकिल्बिषाम् अहनिष्यत् कथं योषाम् धर्मज्ञ इति यो मतः तत्त्वं जिघांससे कस्मात् दीनामकृतकिल्बिषाम् अहनिष्यत् कथं योषाम् धर्मज्ञ इति यो मतः प्रहरन्ति न वै स्त्रीषु कृतागस्वपि जन्तवः किमुत त्वद्विधाराजन् करुणादीनवत्सलाः प्रहरन्ति न वै स्त्रीषु कृतागस्वपि जन्तवः मां विपाट्या जरां मां विपाट्या जरां नावम् यत्र विश्वं प्रतिष्ठितम् आत्मानं च प्रजाश्चेमाः कथमम्भसि दास्यसि श्री अरगे नमः।